दशकं 44 नामकरणं जातकफलकथनं च। गूढं वसुदेवगिरा कर्तुं ते निष्क्रियस्य संस्कारान् हृद्गतहोरा तत्त्वो गर्गमुनि त्वद्गृहं विभो गतवान्। नन्दोतनन्दितात्मा वृन्दिष्टं मानयन्नमुं यमिनां मन्दस्मितार्धम् ऊचे त्वत्संस्कारान् विधातुम् उत्सुकधीः। यदुवंशाचार्यत्वात् सुनिवृत्तम् इदमार्यकार्यमिति कथयन् गर्गो निर्गतपुलकः चक्रे तव साग्रजस्य नामानि। कथमस्य नाम कुर्वे सहस्रनाम्नो ह्यनन्तनाम्नो वा इति नूनं गर्गमुनिः चक्रे तव नाम रहसि विभो। कृषिधातुर्नकाराभ्यां सत्तानन्दात्मतां किलाभिलपत् जगद् अगकर्षित्वं वा कथयदृशि कृष्णनाम ते व्यतनोत्। अन्यांश्च नामभेदान् व्याकुर्नग्रजे च रामादीन् अतिमानुषानुभावं न्यगदत्वाम् अप्रकाशयन् पित्रे। स्निह्यति यस्तव पुत्रे मुह्यति सनमायिकैः पुनः शोकैः द्रुह्यति यः स तु नश्येत् इति अवदत्ते महत्वं ऋषिवर्यः। जेष्यति बहुतरदैत्यान् नेष्यति निजबन्धुलोकम् अमलपदं श्रोष्यति सुविमलकीर्तिः अस्येति भवद्विभूतिं ऋषिरुचे। अमुनैव सर्वदुर्गं तरितास्तकृतास्तमत्र तिष्ठध्वं हरिरेवेत्य न बिलपन् इत्यादि त्वाम् अवर्णयत् स मुनिः। गर्गेत निर्गतेऽस्मिन् नन्दितनन्दादिनन्द्यमानस्त्वं मद्गतम् उद्गतकरुणो निर्गमय श्रीमरुत्पुराधीश। श्रीकृष्ण शरणं मम गोपिका जीवनस्मरणं गोविन्द गोविन्द।